समृद्धं सौभाग्यं सकलवसुधायाः किमपि तन् महेश्वर्यं लीला जनित जगतः खण्डपरशोः श्रुतीनां सर्वस्वं सुकृतमथमूर्तं सुमनसाम् सुधा सौन्दर्यं ते सलिलमशिवं नः शमयतु दरिद्राणां दैन्यं दुरितमथ दुर्वासनहृदाम् द्रुतं दूरीकुर्वन् सकृदपि गतो दृष्टिसरणिम् अपि द्रागाविद्या द्रुमदलनदीक्षा गुरुरिह प्रवाहस्ते वारां श्रियमयमपारां दिशतु नः उदञ्चन्मार्तण्ड स्फुटकपटहेरम्बजननी कटाक्ष व्याक्षेप क्षणजनित संक्षोभनिवहाः भवन्तु त्वङ्गन्तो हरशिरसि गङ्गातनुभुव सरङ्गाः प्रोत्तुङ्गा दुरितभयभङ्गाय भवताम् तवालम्बादम्ब स्फुरदलघुगर्वेण सहसा मया सर्वे वज्ञा सरणिमथनीताः सुरगणाः इदानीमौदास्यं भजसि यदि भागीरथि तदा निराधारो हारो दिमि कथय केशामिह पुरः स्मृतिं याता पुंसामकृत सुकृतानामपि च या हरत्यन्तस्तन्द्रां तिमिरमिव चन्द्रांशुसरणिः इयं सा ते मूर्तिः सकलसुरसंसेव्यसलिला ममान्तः सन्तापं त्रिविधमपि पापं च हरताम् अपि प्राज्यं राज्यं तृणमिव परित्यज्य सहसा विलोलद्वानीरं तव जननि तीरं श्रितवताम् सुधातः स्वादीय सलिलभरमातृप्ति पिबताम् जनानामानन्दः परिहसति निर्वाणपदवीं प्रभाते स्नातीनां नृपतिरमणीनां कुचतटी गतो यावन्मातर्मिलति तव तोयैर्मृगमदः मृगास्तावद्वैमानिकशतसहस्रैः परिवृता विशन्ति स्वच्छन्दं विमलवपुषो नन्दनवनम् स्मृतं सद्यः स्वान्तं विरचयति शान्तं सकृदपि प्रगीतं यत्पापं झटिति भवतापं च हरति इदं तद्गङ्गेति श्रवणरमणीयं खलु पदम् मम प्राणप्रान्ते वदनकमलान्तर्विलसतु यदन्तः खेलन्तो बहुलतरसन्तोषभरिता
नकानाकाधीश्वर नगर साकांक्ष मनसः निवासाल्लोकानां जनिमरण शोकापहरणम् तदेतत्ते तीरं श्रमशमनधीरं भवतु नः न यत् साक्षाद्वेदैरपि गलितभेदैरवसितम् न यस्मिन् जीवानां प्रसरति मनोवागवसरः निराकारं नित्यं निजमहिमनिर्वासिततमो विशुद्धं यत्तत्त्वं सुरतटिनिक्तत्वं न विषयः महादानैर्ध्यानैर्बहुविधवितानैरपि च यन् न लभ्यं घोराभिः सुविमलतपोराशिभिरपि अचिन्त्यं तद्विष्णोः पदमखिलसाधारणतया ददानाकेनासि त्वमिह तुलनीया कथय नः नृणामीक्षामात्रादपि परिहरन्त्या भवभयम् शिवायास्ते मूर्तेः कैह महिमानं निगदतु अमर्षम्लानायाः परममनुरोधं गिरिभुवो विहाय श्रीकण्ठः शिरसि नियतं धारयति यां विनिन्द्यान्युन्मत्तैरपि च परिहार्याणि पतितैः रवाच्यानि व्रात्यैः सपुलकमपास्यानि पिशुनैः हरन्ति लोकानामनवरतमेनांसि कियतां कदाप्यश्रान्ता त्वं जगति पुनरेका विजयसे स्खलन्ति स्वर्लोकादवनितलशोकापहृतये जटाजूटग्रन्थौ यदसि विनिबद्धा पुरभिदा अये निर्लोभानामपि मनसि लोभं जनयताम् गुणानामेवायं तव जननि दोषः परिणतः जडानन्धान् पङ्गून् प्रकृतिबधिरानुक्तिविकलान् ग्रहग्रस्तानस्ताखिलदुरितनिस्तारसरणीन् निलिम्पैर्निर्मुक्तानपि च निरयान्तर्निपततो नरानं वक्त्रातुं त्वमिह परमं भेषजमसि स्वभावस्वच्छानां सहजशिशिराणामयमपा मपारस्ते मातर्जयति महिमा कोऽपि जगति मुदायं गायन्ति द्युतिलमनवद्य द्युतिभृतः समासाद्याद्यापि स्फुटपुलकसान्द्राः सगरजाः कृतक्षुद्रैनस्कानथ झटिति सन्तप्तमनसः समुद्धर्तुं सन्ति त्रिभुवनतले तीर्थनिवासिनः
निवहाः अपि प्रायश्चित्त प्रसरण पथातीत चरिता नरानूरीकर्तुं त्वमिव जननि त्वं विजयसे निधानं धर्माणां किमपि च विधानं नवमुदाम् प्रधानं तीर्थानाममलपरिधानं त्रिजगतः समाधानं बुद्धेरथ खलु तिरोधानमधियाम् श्रियामाधानं नः परिहरतु तापं तव वपुः पुरोधावं धावं द्रविणमदिराघूर्णितदृशाम् महीपानां नानातरुणतरखेदस्य नियतम् ममैवायं मन्तु स्वहितशतहन्तुर्जडधियो वियोगस्ते मातर्यदिह करुणातः क्षणमपि मरुल्लीलालोलल्लहरिलुलिताम्भोजपटली स्खलत्पांशुव्रातच्छूरणविसरत्कुङ्कुमरुचि सुरस्त्रीवक्षोजक्षरदगरुजम्बालजटिलम् जलं तेजं बालं मम जननजालं जरयतु समुत्पत्तिः पद्मारमणपदपद्मामलनखा निवासः कन्दर्प प्रतिभटजटाजूटभवने अथायं व्यासङ्गो हतपतितनिस्तारणविधौ न कस्मादुत्कर्षस्तव जननि जागर्तु जयति नगेभ्यो यान्तीनां कथय तटिनीनां कथमया पुराणां संहर्तुः सुरधुनिकपर्दोधिरुरुहे कया वा श्रीभर्तुः पदकमलमक्षालिसलिलैः तुलालेशो यस्यां तव जननि दीयेत कविभिः विधत्तां निःशङ्कं निरवधि समाधिं विधिरहो सुखं शेषेतां हरिरविरतं नृत्यतु हरः कृतं प्रायश्चित्तैरलमथ तपोदानयजनैः सवेत्रीकामानां यदि जगति जागर्ति जननी अनाथः स्नेहार्द्रां विगलितगतिः पुण्यगतिदां पतन् विश्वोद्धर्त्रीं गदविगलितः सिद्धभिषजम् सुधा सिन्धुं तृष्णाकुलितहृदयो मातर्मयम् शिशुः सम्प्राप्तस्त्वामहमिह विदध्याः समुचितम् विलीनो वैवैव स्वतनगरकोलाहलभरो गता दूता दूरं क्व
क्वचिदपि परेतान् मृगयितुम् विमानानां व्रातो विदलयति वीथिर्दिविशदाम् कथा ते कल्याणी यदवधिमहि मण्डलमगात् स्फुरत्कामक्रोध प्रबलतर सञ्जात जटिल ज्वर ज्वालाजाल ज्वलित वपुषां नः प्रतिदिनम् हरन्तां सन्तापं कमपि मरुदुल्लासलहरी छटा चञ्चत्पाथः कणसरणयो दिव्यसरितः इदं हि ब्रह्माण्डं सकलभुवनाभोगभवनम् तरङ्गैर्यस्यान्तर्लुठति परितस्तिन्दुकमिव स एष श्रीकण्ठ प्रवितत् जटाजूटजटिलो जलानां सङ्घातस्तव जननि तापं हरतु नः त्रपन्ते तीर्थानि त्वरितमिह यस्योद्धृतिविधौ करं कर्णे कुर्वन्त्यपि किल कपाली प्रभृतयः इमं त्वं मामम्ब त्वयि अमनुकम्पार्द्रहृदये पुनाना सर्वेषामघमथनदर्पं दलयसि श्वपाकानां व्रातैरमितविचिकित्सा विमुक्तानामेकं किल सदनमेनः परिषदाम् अहो मामुद्धर्तुं जननि घटयन्त्याः परिकरम् तव श्लाघां कर्तुं कथमिव समर्थो नरपशुः न कोऽप्येतावन्तं खलु समयमारभ्य मिलितो यदुद्धारादाराद्भवति जगतो विस्मयभरः इति मामीहां ते मनसि चिरकालं स्थितवती मयं सम्प्राप्तोऽहं सफलयितुमम्ब प्रणयनः श्ववृत्तिव्यासङ्गो नियतमथमेथ्या प्रलपनम् कुतर्केष्वभ्यासः सततपरपैशून्यमननम् अपि श्रावं मम तु पुनरेवं गुणगणा नृते त्वत्को नाम क्षणमपि निरीक्षेत वदनम् विशालाभ्यामाभ्यां किमिह नयनाभ्यां खलु फलम् नयाभ्यामालीढा परमरमणीया तव तनुः अयं हि न्यक्कारो जननि मनुजस्य श्रवणयोर्ययोर्नान्तर्यातस्तव लहरीलीला कलकलः विमानैः स्वच्छन्दं सुरपुरमयन्ते सुकृतिनः पतन्ति द्राक्पापा जननि नरकान्तः परवशाः
विभागोऽयं तस्मिन्नशुभमयमूर्तौ जनपदे न यत्र त्वं लीलादलितमनुजाशेषकलुषा अपि घ्नन्तो विप्रानविरतमुशन्तो गुरुसतिः पिबन्तो मैरेयं पुनरपि हरन्तश्च कनकम् विहाय त्वय्यन्ते तनुमतनुदानाध्वरजुषा मुपर्यम्बक्रीडन्त्यखिलसुरसम्भावितपदाः अलभ्यं सौरभ्यं हरति सततं यः सुमनसाम् क्षणादेव प्राणानपि विरहशस्त्रक्षतहृदाम् त्वदीयानां लीलाचलितलहरीणां व्यतिकरात् पुनीते सोऽपि द्रागः पवमानस्त्रिभुवनम् कियन्तः सन्त्येके नियतमिह लोकार्थघटकाः परे पूतात्मानः कति च परलोकप्रणयिनः सुखं शेते मातस्तव खलु कृपातः पुनरयम् जगन्नाथः शाश्वत्त्वयि निहितलोकद्वरभरः भवत्या हि व्रात्याधमपतितपाखण्डपरिषत् परित्राणस्नेहश्लथयितुमशक्यः खलु यथा ममाप्येवं प्रेमादुरितनिवहेष्वम्ब जगति स्वभावोऽयं सर्वैरपि खलु यतो दुष्परिहरः प्रदोषान्तर्नृत्यस्फुरमथनलीलोद्धृतजटा तटा भोगप्रेङ्खल्लहरिभुजसन्तानविधुतिः बिलक्रोडक्रीडजलडमरुटङ्कारसुभगस्तरो धत्तां तापं त्रिदशतटिनी ताण्डवविधिः सदैव त्वय्येवार्पितकुशलचिन्ताभरमिमम् यदि त्वं मामम्ब त्यजसि समयेऽस्मिन् सुविषमे तदा विश्वासोऽयं त्रिभुवनतलादस्तमयते निराधाराचेयं भवति खलु निर्व्याजकरुणा कपर्दादुल्लस्य प्रणयमिलदर्धाङ्गयुवतेः पुरारेः प्रेङ्खन्त्यो मृदुलतरसीमन्तसरणौ भवान्या सापत्न्यस्फुरितनयनं कोमलरुचा करेणाक्षेप्तास्ते जननि विजयन्तां लहरयः प्रपद्यन्ते लोकाः कति न भवतीमत्र भवति मुपाधिस्तत्रायं स्फुरति यदभीष्टं वितरसि शपेतुभ्यं मा
स्वभावादेव त्वय्यमितमनुरागं विधृतवान् ललाटे यालोकैरिह खलु सलीलं तिलकिता तमोहन्तुं धत्ते तरुणतरमार्तण्डतुलनाम् विलुम्पन्ति सद्यो विधिलिखितदुर्वर्णसरणिं त्वदीया सामृत्स्ना मम हरतु कृत्स्नामपि चुचम् नरान्मूढांस्तत्तज्जनपदसमासक्तमनसो हसन्तः सोल्लासं विकचकुसुमव्रातमिषतः पुनानाः सौरम्यै सततमलिनो नित्यमलिनान् सखायो नः सन्तु त्रिदशतटिनीतीरतरवः यजन्ते के देवान् कठिनतरसेवांस्तदपरे वितानव्यासक्ता यमनियमरक्ताः कतिपये अहं तु त्वन्नाम स्मरणकृतकामस्त्रिपथगे जगज्जालं जाने जननि तृणजालेन सदृशम् अविश्रान्तं जन्मावधि सुकृतजन्मार्जनकृताम् सतां श्रेयः कर्तुं कति न कृतिनः सन्ति विबुधाः निरस्तालम्बानामकृतसुकृतानां तु भवति विनामुष्मिं लोके न परमवलोके हितकरम् पयः पीत्वा मातस्तव सपदीयातः सहचरैर्विमूढैः सन्द्रन्तुं क्वचिदपि न विश्रान्तिमगमम् इदानीमुत्सङ्गे मृदुपवनसञ्चारशिशिरे चिरादुन्निद्रं मां सदय हृदयेशायचिरम् बधानद्रागेव द्रढिमरमणीयं परिकरम् किरीटे बालेन्दुं नियमय पुनः पन्नगगणैः न कुर्यास्त्वं हेलामितरजनसाधारणतया जगन्नाथस्यायं सुरधुनिसमुद्धारसमयः शरच्चन्द्रश्वेतां शशिशकलश्वेतालमुकुटां करैः कुम्भाम्भोजे वरभयनिरासौ च दधती सुधाधाराकाराभरणवसनां शुभ्रमकर स्थितां त्वां ये ध्यायन्त्युदयति न तेषां परिभवः दरस्मितसमुल्लसत् वदनकान्तिपूरामृतैर्भवज्ज्वलनभर्जितान् निशमूर्जयन्ती नरान् चिदेकमयचन्द्रिका चयचमत्कृतिं तन्वती तनोतु
पातु मम शन्तनोः सपदि शन्तनोरङ्गना। मन्त्रैर्मीलितमौषधैर्मुकुलितं त्रस्तं सुराणां गणैः स्रस्तं सान्द्रसुधारसैर्विदलितं गारुत्मतैर्ग्रावभिः वीचिक्षालितकालियाहितपदे स्वरलोककल्लोलिनी त्वं तापं तिर्याधुना मम भव ज्वालावलीढात्मनः। द्यूते नागेन्द्रकृति प्रमथगणमणि श्रेणिनन्दीन्दुमुख्यं सर्वस्वं हारयित्वा स्वमथ पुरभिदि द्राक्पणीकर्तुकामे। साकूतं हेमवत्या मृदुलहसितया वीक्षितायास्तवाम्ब व्यालोलोल्लासिवल्गल् लहरिनग्नघटी ताण्डवं नः पुनातु। विभूषितानङ्गरिपुत्तमाङ्गा सद्यः कृतानेकजनार्तिभङ्गा मनोहरो तुङ्गचलत्तरङ्गा गङ्गा ममाङ्गान्यमलीकरोतु। इमां पीयूषलहरीं जगन्नाथेन निर्मितां यः पठेत् तस्य सर्वत्र जायन्ते सुखसम्पदः।